तो सूर्याय सहस्ररश्मये सहस्रशाखान्वित संभवात्मने सहस्रयोगोद्भव भाव भागिने सहस्रसंख्यायुगधारिणे नमः। यन्मण्डलं दीप्तिकरं विशालं रत्नप्रभं तीव्रमनादिरूपं दारिद्र्यदुःखक्षयकारणं च पुनातु मां दत्स विदुर्वरेण्यम्। यन्मण्डलं देवगणैः सुपूजितं विप्रैस्तुतं भावनमुक्तिकोविदं तन्देवदेवं प्रणमामि सूर्यं पुनातु मां दत्स विदुर्वरेण्यम्। यन्मण्डलं ज्ञानघनं त्वगम्यं त्रैलोक्यपूज्यं त्रिगुणात्मरूपं समस्ततेजोमयदिव्यरूपं पुनातु मां दत्स विदुर्वरेण्यम्। यन्मण्डलं गूढमतिप्रबोधं धर्मस्य वृद्धिं कुरुते जनानां यत्सर्वपापक्षयकारणं च पुनातु मां दत्स विदुर्वरेण्यम्। यन्मण्डलं व्याधिविनाशलक्षं यर्ग्यदुःसामसु सम्प्रगीतं प्रकाशितं येन च भूर्भुवः स्वः पुनातु मां दत्स विदुर्वरेण्यम्। यन्मण्डलं वेदविदो वदन्ति गायन्ति यच्चारणसिद्धसङ्घाः यद्योगिनो योगजुषाञ्च सङ्घाः पुनातु मां दत्स विदुर्वरेण्यम्। यन्मण्डलं सर्वजनैश्च पूजितं ज्योतिश्च कुर्यादिहमर्त्यलोके यत्कालकालाद्यमनादिरूपं पुनातु मां दत्स विदुर्वरेण्यम्। यन्मण्डलं विष्णुचतुर्मुखाख्यं यदक्षरं पापहरं जनानां यत्कालकल्पक्षयकारणं च पुनातु मां दत्स विदुर्वरेण्यम्। यन्मण्डलं विश्वसृजं प्रसिद्धं उत्पत्तिदक्षप्रलयप्रगल्भं यस्मिन् जगत्संहरतेऽखिलं च पुनातु मां दत्स विदुर्वरेण्यम्। यन्मण्डलं सर्वगतस्य विष्णोः आत्मा परं धाम विशुद्धतत्त्वं सूक्ष्मान्तरैर्योगपथानुगम्यं पुनातु मां दत्स विदुर्वरेण्यम्। यन्मण्डलं वेदविदोपगीतं यद्योगिनां योगपथानुगम्यं तत्सर्ववेद्यं प्रणमामि सूर्यं पुनातु मां दत्स विदुर्वरेण्यम्। सूर्यमण्डलसुस्तोत्रं यः पठेत् सततं नरः सर्वपापविशुद्धात्मा सूर्यलोके महीयते। इति श्रीभविष्योत्तरपुराणे श्रीकृष्णार्जुनसंवादे सूर्यमण्डलस्तोत्रम्।